तामर स्तोत्र भक्तामर प्रणतमौलिमणि प्रभाणामुद्योतकं दलितपापतमो वितानं सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पततां जनानां यः संस्तुतय सकलवाङ्मय तत्त्वबोधादुद्भूतबुद्धिपटुभिः सुरलोकनाथे स्तोत्रैर्जगत्त्रितयचित्तहरेरुदारे स्तोषे किलाहमपि तं प्रथमं जिनेन्द्रं बुद्ध्या विनापि विबुधार्चितपादपीठ स्तोतुं समुद्यतमतिर्विगततिरपोहं बालं विहाय जलसंस्थितमिन्दुबिम्बम् मन्यक इच्छति जनः स सा ग्रहीतुं वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमः सुरगुरुप्रतिमोऽपि बुद्ध्या कल्पान्तकालपवनोद्दत न कृचक्रं को वा तरीतुमलमं मुनिधिम्बुजाभ्यां सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्तः प्रीत्यात्मवीर्यमविचार्य मृगी मृगेन्द्रं नाभेति किं निजशिशोः परिपालनार्थम् अल्पश्रुतं श्रुतवतां परिहासदाम त्वद्भक्तिरेव मुखरीकृते बलान्मां यत्को किल मदो मधुरं विरोति तच्चारुचाम्रकलिकानिकरैकहेतु त्वत्संस्तवेन भवसन्ततिसन्निबद्धं पापं क्षणात् क्षमुपैति शरीरभाजम् आक्रान्तलोकमलिनीलमशेषमाशु सूर्याशुभिन्नमिव शार्वरमन्धकारं मत्वेति नाथ तव संस्तवनं मयेदमारभ्यते तनुध्यापि तव प्रभावात् चेतो हरिष्यति सतां नलिनी दलेषु मुक्ताफलद्युतमुपैति ननूदबिन्दु आस्तां तव स्तोनमस्य समस्तदोषं त्वत्सङ्कतापि जगतां दुरितानि हन्ति दूरे सहस्रकिरणकृते प्रभेवम् पद्माकरेषु जलजानि विकासभाजी नात्यद्भुतं मोनभूषणभूतनाथ भूतैर्गुणैर्भुवि भवन्तमभीष्टवन्त तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं य इह नात्मसमं करोति दृष्ट्वा भवन्तमनिमेषविलोकनीयं नान्यत्रतोषुमपयाति जनस्य चक्षु पीत्वापय शशिकरद्युतिदुग्धसिन्धोक्षारं जलं जलनिधैरसितुं क इच्छति यशान्तरागरुचिभिः परमाणुभिस्वं निर्मापितस्त्रिभुवनैकललामभूत तावन्तैव खलु ते प्रणव पृथिव्यां यत्ते समानमपरं नहि रूपमस्ति वक्त्रं क्व ते सुरनरोरकनेत्रहारी निःशेषनिर्जितजगतरीत्योपमानं बिम्बं कलङ्कमलिनं को निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पं सम्पूर्णमण्डलशशाङ्ककलाकलापशुभ्रागुणास्त्रिभुवनं तव लङ्घयन्ति ये संशतास्ति जगदीश्वरनाथमेकं कस्तान्निवार्यति संचरतो यथेष्टम् चित्रं किमत्र यदि ते दशाङ्नाभिर्नितं मनागपि मनो न विकारमार्गं कल्पान्तकालमरुताचलिताचलेन किं मन्दरादिशिखरं चलितं कदाचित् निर्धूमवर्तिरपवर्जिततैलपूर कृत्स्नं जगत्त्रयमदं प्रकटीकरोषि गम्यो न जातु मरुतां चलिताचलानां दीपोपरस्तमस्यनाथ जगत्प्रकाशं नास्तं कदाचिदुपयासि न राहुगम्य स्पष्टीकरोषि सहसा युगपज्जगन्ति नाम्भोदरोदरिनिरुद्धमहाप्रभाव सूर्यातिशायि महिमासि मुनीन्द्रलोके नित्योदयं दलितमोहमहान्धकारं गम्यं न राहुवदनस्य न वारिदानं विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतयज्जगदपूर्वशशाङ्कबिम्बं किं शर्वरीषु शशनानि विवस्वतावा युष्मन्मुखेन्दुदलितेषु तमस्सु नाथ निष्मन्नशालि वनशालिनि जीवलोके कार्यं कियज्जलधरैर्जलभारनम्रे ज्ञानं यथा त्वयि विभाति कृतावकाशं नैवं तथा हरिरादिषु नायकेषु तेजो तेजस्फुरणमनिषीयाति यथा महत्त्वं नैवं तु काचशिखले किरणाकुलेऽपि मन्येवरं हरिरादे एव दृष्टादृष्टेषु ये हृदयं ते तोषमिति किं वीक्षितेन भवता भुवि येन नान्य कश्चिन्मनो हरति नाथ भवान्तरेऽपि स्त्रीणां शतानि शतशो जनयन्ति पुत्रान् नान्यासुतं तदुपमं जननी प्रसूता सर्वादिशो ददति भानि सहस्ररश्मिं प्राचेव दिग्जनयति स्फुरदंशुजालं त्वामामनन्ति मुनयः परमं पुमांसमादित्यवर्णममलं तमसः पुरस्तात् त्वामेव सम्यगुपलभ्य जयन्ति मृत्युं नान्यः शिवशोपदस्य मुनीन्द्रपन्था त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यं ब्रह्माण्डमीश्वरमनन्तमनङ्गकेतुं योगीश्वरं विदितयोगमनेकमेकं ज्ञानस्वरूपममलं प्रवदन्ति सन्तः बुद्धस्वमे विबुधाच्युत बुद्धिबोधा त्वं शङ्करोऽसि भुवनत्रये शङ्करत्वात् धातासि धीरशोमार्गविधैर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि तुभ्यं नमस्त्रिभुवनार्तिहराय नाथ तुभ्यं नमः क्षततलामलभूषणाय तुभ्यं नमस्ते जगतः परमेश्वराय तुभ्यं नमो जिनभवोदधिशोषणाय को विस्मयोत्तर यदि नाम गुणैरशेषस्त्वं संशतो निरवकाशते आमनीषदोषैरुपात विविधाशय जातगर्वे स्वप्नान्तरेऽपि न कदाचिदपीक्षितोऽसि उच्चैर्शोकतरुसंशतमुन्मयूखम् आभातिरूपममलं भवतो नितान्तं स्पष्टोल्लसत्किरणमस्ततमो वितानं बिम्बं रवेर्वपयोदरपार्श्ववर्ति सिंहासने मणिमयूखशिखाविचित्रे विभ्राजते तव वपुः कनकावदातं बिम्बं यदुलसदंशुलतावितानं तुङ्गोदयाद्शिरसिव सहस्ररश्मिकुन्दावदातचलचामरचारुशोभं विभ्राजते तव वपुः किल धौतकान्तं
उद्यच्च शाङ्कशुचिनिर्झरवारिधारमुच्चैस्तटं सुरगिरेर्वशातकौमहं शत्रत्रयं तव विभाति शशाङ्ककान्तमुच्चैस्ततं सगितभानुकरप्रतापं मुक्ताफलप्रखरजालविवृद्धशौभं प्रख्यापयत् त्रिजगतः परमेश्वरत्वं गम्भीरताररवपूरितदिग्विभागस्त्रैलोक्यलोकशुभसङ्गमभूतिदक्ष सधर्मराज्य घोषण घोषकसंख्येदुन्दुभिर्तुनतते यशसप्रवादि मन्दारसुन्दरनमेरुसुपारिजातं सन्तानकादिकुसुमोत्करवृष्टिरुद्गा गन्धोदबिन्दुशुभमन्दमरुत्प्रपाता दिव्यादिभः पतततैव च सां ततिर्वा शुम्भत्प्रभावले भूरिविभाविभोस्ते लोकत्रये द्युतिमतां द्युतिमाक्षिपन्ति प्रोद्यद्दिवाकरनिरन्तरभूरिसङ्ख्या दीप्त्याजयत्यपनिशामपि सोमसौम्यं स्वर्गापवर्गगममार्गविमार्गणेष्ट सधर्मता तु कथनैकपटुस्त्रिलोक्या दिव्यध्वनिर्भवति ते विशदार्थ सर्वभाषा स्वभावपरिणामगुणैः प्रयोज्य उन्निद्रहें नवपङ्कजपुञ्जकान्ति पर्युल्लसन्नखमयूखशिखाभिरामं पादौ पदानि तवयत्र जिनेन्द्रदत्तः पद्मानि तत्र बुधा परिकल्पयन्ति इत्थं यथा तव विभूतिर्भुज्जिनेन्द्रधर्मोपदेशनविधौ न तथा पुरस्य यादृक्प्रभादिनकृतः प्रतान्धकारः तादृक्कुतो ग्रगणस्य विकासिनोऽपि श्रोतन्मदाविलविलोलकपोलमूलमत्तभ्रमद्भ्रमरनादविवृद्धकोपम् ऐरावताभिमिवमुद्धतमापतन्तं दृष्ट्वा भयं भवति नो भवदाशितान् भिन्नेबकुम्भगलदुज्ज्वलशोणिताक्तमुक्ताफलप्रकरभूषितभूमिभागबद्धक्रमक्रमगतं हरिणाधिपोऽपि नाक्रामति क्रमिकाचलसंशितं ते कल्पान्तकालपवनोद्धतवह्नि कल्पं दावानलं ज्वलितमुज्ज्वलमुत्स्फुलिङ्गं विश्वं जिगत्सुमिव सम्मुखमापतन्तं त्वन्नामकीर्तनजलं शमयत्यशेषं रक्तक्षणं समदकोकिलकण्ठनीलं क्रोधोद्धतं फणिनमुत्फणमापतन्तम् आक्रामति क्रमयुगेण निरस्तशङ्कस्त्वन्नामनाग्दमनीहृदयस्य पुंसवल्गत्वरङ्गगजगर्जितभीमनाद माजोबलं बलवतामपि भूपतीनामोद्यद्दिवाकरमयूखशिखापविधं तत्कीर्तनात्तमिवाशुभिधामपैति कुन्ताग्रभिन्नगजशोणितवारिवाह वेगावतारतरणातुर्योधभीमे युद्धे जयं विजितदुर्जयजेयपक्षास्त्वत्पादपङ्कजवनाशयिनो लभन्ते अम्भोनिरोक्षभितभीषणनक्तचक्रपाठिनपीठवैदोल्बणवाडवाग्नो रङ्गतरङ्गशिखरस्थित्यानपात्रास्तासं विहाय भवतः स्मरणाद्वजन्ति उद्भूतभीषणजलोदरभारभुग्ना शोच्यां दशामुपगताश्रुतजीविताशा त्वत्पादपङ्कजरजोऽमृतदिग्धदेहा मर्त्या भवन्ति मकरध्वजतुल्यरूपा आपादकण्ठमरुशङ्खलवेष्टिताङ्गा गाढं बृहन्निगडकोटिनिगृष्टजङ्गा त्वन्नाम मन्त्रमनिशं मनुजा स्मरन्तः सद्यः स्वयं विगतबन्धभिः अभवन्ति मत्तद्विपेन्दुमुगराजतवानलाहि सङ्ग्रामवारिधिमहोदरबन्धनोत्थं तस्याशुनाशमपयाति भयम्येव यस्तावकं स्तवं मतिमानधीते स्तोत्रसजं तव जिनेन्द्रगुणैर्निबद्धां भक्त्या मया विविधवर्णविचित्रपुष्पं दत्ते जनो यः कण्ठगतामजस्रं तं मानतुङ्गमवशासमुपैति लक्ष्मी इति श्रीमान्तुङ्गाचार्यविरचितमादिनाथ स्तोत्रं समाप्तम्।